श्री शिवस्तोत्रम् भानुप्रोक्तम् ऋतं सत्यं परं ब्रह्म पुरुषं कृष्णपिंगलं ऊर्ध्वरेतं विरूपाक्षं विश्वरूपं वदन्ति तं सत्यं ज्ञानं अनंतं च तद्ब्रह्म परमं विदुः ततो भीतः स वातोऽपि वाति सूर्योऽप्युदेति सः अग्निरिन्द्रश्च भीतश्च मृत्युर्धावति पञ्चमः इयमानन्दमीमांसा तत्स्वरूपमगोचरम् यस्य प्रसादलेशेन सर्वे नारायणादयः सुरः कृतार्थस्तं देवं शरणं यामि शंकरं संहारकाले संप्राप्ते ब्रह्म नारायणादिकान् संहृत्य लीलां कुरुते यः सदैव सदाशिवः यस्य प्रसादादशिवापहारो यस्य प्रसादाज्जननापहारः यस्य प्रसादेन जरापहारः तमेव देवं शिवमाश्रयामः शिव इत्युच्चरन्नाम मनुजस्यच्छिवालयः तस्य देवस्य महिमा वेदानामप्यगोचरः सहस्रजिह्वोऽपि न यस्य तत्त्वं स्तोतुं समर्थश्चतुरा ननु वा नारायणो वा तमुमा सहायम् आनन्दकन्दं हृदि भावयामः यमाहुरीशं परमं वरेण्यं सर्गस्थितीनामपि हेतुभूतं तमेव देवोत्तममिन्दुखण्ड शोभासमालङ्कृतमाश्रयामः यल्लीलास्वेदराशे सुरसरिदचलाधीशकन्या यदंके यन्मौलौ चन्द्ररेखा विलसति सततं यज्जटा जूटमाला ताराणामेव हारोऽप्युरसि नवलषद् विल्वमाला विलोला तत्पादाम्भोजभृङ्गो भवतु मम मनस्त्यक्तसंसारगन्धम् लोके भाग्यसुधाम्बुराशिरहितास्ते ये तदा शंकर ध्यानानन्दविहीनहीनमनसः ते दुर्भगाः सर्वदा कल्पान्तेऽपि न मुक्तिरित्यपि मिता संसारिणस्ते सदा सर्वे नारकिणोऽपि तत्कुलमिति स्यात्पुल्कसानां कुलं यस्यान्तःकरणं महेश्वरपदां भोजार्चने सादरम् तन्नामस्मरणेऽपि तत्सुखकथा वार्तानुरक्तं सदा तं प्राहुर्गतकल्मषं मुनिजनाः सर्वेऽपि तं केवलं वेद्यं प्राहुरमन्दपुण्यविभवं भावं भवाभ्यर्चकम्
आकल्पं विजयी स एव स शुभा रम्भैकभूर्भासुरः सस्यादिन्दुकलावतंस चरणां भोजार्चकानां प्रियः यस्यादुत्तम सम्पदामपि निधे सस्यत्सुराणामपि प्रायः सेव्य इति प्रभूत विभवो भावो न किं दुर्लभा स्वप्ने पियस्य शिवलिंग विलोकनेच्छा स्वच्छा भविष्यति भवार्चन जात पुण्यैः तत्पाद पद्मजरजो मणिमञ्जरीव धन्योत्तमो ऋषिरसि स्फुरतीह धीरे अज्ञात्वापि शिव प्रसाद विभवं स्वं शंकराराधन ध्यानालंकृति चित्तवृत्तिरसकृत् यद्वा सकृत् सादरं तं मुक्तं प्रवदन्ति पावनमिति प्राहुर्मुनीन्द्राः सुराः तं रत्नं जगतीतलस्य सततं वन्दे मुहुः सादरं यो भक्त्या रजनीमुखे सुगिरिशं सम्पूज्य बिल्वादिभिः नैवेद्यादि समर्पणेन च मुहुर्नाट्यैः प्रणामैरपि सन्तुष्टस्तमपस्तदुःखनिकरं मन्ये सरेवासरित्तीरे लिङ्गमभङ्गबिल्वकमलै राराध्य शङ्गं व्रजेत् शिवरहस्यान्तर्गते भानु प्रोक्तं श्री शिवस्तोत्रम् ॐ नमः शिवाय।